श्री स्तोत्रम् या कुन्देन्दु तुषारहारधवला या शुभ्रवस्तावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवः सदा वन्दिता सा माम् पातु सरस्वती भगवती नेशेष्यजाड्यापहा दोर्भिर्युक्ता चतुर्भिं स्फटिकमणिनीभैरक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासाकुन्देन्दुशङ्खस्फटिकमणिनिभासमानासमाना भाभासमाना समाना, समाना। सामेवाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना सुरासुरसे वितपादपङ्कजा करे विराजत्कमनीय पुस्तका विरीचि पत्नी कमलासनस्थिता सरस्वती नृत्यतु वाचि मे सदा सरस्वती सरसि जके सरप्रभा तपस्विनी सितकमलासनप्रिया घनस्तनी कमलविलोललोचना मनस्विनी भवतु वरप्रसादिनी सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वतीं नमस्तुभ्यं सर्वदेवी नमो नमः शान्तरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलायै नमो नमः विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः शुद्धस्फटिकरूपायै सूक्ष्मरूपे नमो नमः शब्दब्रह्मश्चतुर्हस्ते सर्वसिद्ध्यै नमो नमः मुक्तालङ्कृतसर्वाङ्ग्यै नमो नमः मूलमन्त्रस्वरूपायै मूलशक्त्यै नमो नमः मनोमणिमहायोगे वागीश्वरे नमो नमः वाग्भ्यै वरदहस्तायै वरदायै नमो नमः वेदायै वेदरूपायै वेदान्तायै नमो नमः गुणदोषविवर्जिन्यै गुणदीप्त्यै नमो नमः सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः सम्पन्नायै कुमार्यै च सर्वज्ञेन नमो नमः योगानार्य उमादेव्यै योगानन्दे नमो नमः दिव्यज्ञानत्रिनेत्रायै दिव्यमूर्त्यै नमो नमः अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः अणुरूपे महारूपे विश्वरूपे नमो नमः अणिमाद्यष्टसिद्ध्यायै आनन्दायै नमो नमः ज्ञानविज्ञानरूपायै ज्ञानमूर्ते नमो नमः नानाशास्त्रस्वरूपायै नानारूपे नमो नमः पद्मदा पद्मवंशा च पद्मरूपेण नमो नमः परमेष्ठ्यै परामूर्त्यै नमस्ते पापनाशिनि महादेव्यै महाकाल्यै महालक्ष्म्यै नमो नमः ब्रह्मविष्णुशिवायै च ब्रह्मनार्यै नमो नमः कमलाकरपुष्पा च नमो नमः कपालीकर्मदीप्तायै कर्मदायै कर्म नमो नमः सायं प्रातः पठेन्नित्यं षण्मासात् सिद्धिरुच्यते चोरव्याघ्रभयन्नास्ति पठतां शृण्वतामपि इत्थं सरस्वतीस्तोत्रम् अगस्त्यमुनिवाचकम् सर्वसिद्धिकरं द्रोणां सर्वपापप्रणाशनम् इति श्री अगस्त्यमुनि सरस्वतीस्तोत्रं सम्पूर्णम्